रामो राजमन सदा विजयते, रामं रमेशं भजे। रामेनाभिहितानि चराचरमुहुः, रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं, रामस्य दासोऽस्म्यहं। रामे चित्तलय सदा भवतु मे, भो राम मामुद्धर। नारायणं नमस्कृत्य नरं चैव नरोत्तमं, देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं, देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ॐ श्री परमात्मने नमः। अथ प्रथमोऽध्यायः, अर्जुनविषादयोगः। धृतराष्ट्र उवाच, धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः, मामका पाण्डवाश्चैव किम कुर्वत सञ्जय। कुर्वत कुर्वत किम कुर्वत हम सञ्जय उवाच, दृष्ट्वा तु पाण्डवानीकम् व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पर्ष्यैतां पाण्डुपुत्राणाम् आचार्य महतीं च मूं, व्यूढां द्रुपदपुत्र त्रेण तव शिष्येन धीमता। अत्र शूरा महेश्वासाः, भीमार्जुन समायुधि, युयुधानो विराटश्च द्रुपदश्च महारथः। धृष्टकेतुश्चेकितान्नः, काशीराजश्च वीर्यवान्, पुरुजित् कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः। युधामन्युश्च विक्रान्तः, उत्तमौजश्च वीर्यवान्, सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्ठाये तानि बोध द्विजोत्तम, नायका मम सैन्यस्य, संज्ञार्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः। अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च, अयनेषु च सर्वेषु यथा अन्ये च बहवः शूराः, मदर्थेत्यप्तजीविताः, नानाशस्त्रप्रहरणाः, सर्वे युद्धविशारदाः। अपर्याप्तं तदस्मात्
फलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितं अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्ध पितामहः सिंहनादं विनद्योच्चैः शङ्खं दध्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मूलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधव पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दध्मौ महाशङ्खम् श्लोक फस्ट् लैन् अस्माकं तु विशिष्टायै विशिष्टायै डोण्ट् स्ट्रेस् द ट अस्माकं तु विशिष्टाये आम् बहु समीचीनम् फर्स्ट् लैन् आफ् दिस् तस्य सञ्जनयन् हर्षं तस्य सञ्जनयन् हर्षं कुरु वृद्ध पितामहः पितामहः और पितामहाः पितामहाः इट् इस् जस्ट् कुरु वृद्धः पितामहः कुरु वृद्धः पितामहः आम् उत्तमम् एण्ड् हियर् सशब्दस्तुमुलो भवत् ऐ हर्ड् इट् एस् भवत इट् इस् नाट् भवत इट् इस् जस्ट् भवत् सशब्दस्तुमुलो भवत् समीचीनम् इट् वास् रियलि नैस् कनक् all the pronunciation like mahaprana visargam pronunciation was perfect thank you astu dhanyavadah